ॐ लम्बोदर नमस्तुभ्यं सततं मोदकप्रिया निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ध्यानाभ्यासवशीकृतेन मनसा तन्निर्गुणं निष्क्रियं ज्योति किंचन योगिनो यदि परं पश्यन्ति पश्यन्तु ते अस्माकं तु तदेव लोचनमचमत्काराय भूयाचिरं कालिन्दी पुलिनोदरे किमभयन् नीलं महो धावति नीलं महो धावति। ओम नमो भगवते वासुदेवाय। अब आगे की जो पारायण आता पंचम पारायण में हिरण्यकशिपु के द्वारा प्रहलाद जी के वध का प्रयत्न करना और नारद जी उसके बारे में क्या कर रहे हैं, वर्णन कर रहे हैं। नारद उवाच पौरोहित्याय भगवान् वृत्ता काव्या किलासुरैः चण्डामर्को सुतो तस्य दैत्यराजा गृहान्तिके तौराज्ञा प्रापितं वारं प्रह्लादं नयकोविदं पाठयामासतुः पाठ्या नन्याश्चासुरबालकान् यत्तत्र गुरुणा प्रोक्तं शुश्रूष्वेणुः पपाठ च न साधु मनसा मेने स्वपरासद्गृहाश्रयम् एकदा सुरराट्पुत्रा मङ्कमारोप्य पाण्डवा पप्रच्छ कथ्यतां वत्स मन्यते साधु यद्भवान्। प्रह्लाद उवाच तत्साधु मन्ये सुरवर्यदेहिनां सदा समुद्विग्नधियामसद्गृहात् हित्वात्मपातं गृहमन्धकूपं वनं गतो यद्धरिमाश्रयेत। नारद उवाच श्रुता पुत्रगिरो दैत्यः परपक्षसमाहितां जहास बुद्धिबालानां विद्यते पराबुद्धिभिः सम्यग् विदार्यतां बालो गुरुगेहे द्विजातिभिः विष्णुपक्षे प्रतीच्छन् न विद्येतास्य धीर्यता गृहमानीतमाहूया प्रह्लादं दैत्ययाजकाः प्रशस्यालक्षणया वाच समपृच्छन्दसामभिः वत्स प्रह्लाद भद्रं ते सत्यं कथय मामृता बालानति कुतस्तुभ्यः मेषा बुद्धिव्यवृज्ययः बुद्धिभेद परकृता उत्ताहुं ते स्वतो भवत् भण्यतां श्रोतकामानां गुरूणां कुलनन्दना। प्रह्लाद उवाच स्वपरश्चेत्य सद्ग्राह पुंसां ह्यन्मायया कृतां विमोहिता धियां दुष्टस्तस्मै भगवते नमः। स यदानुव्रतः पुंसां पशुबुद्धिर्विविध्यते अन्य एष तथान्योः मिति भेदगता सति स एष आत्मा स्वपरेतबुद्धिभिः दुरत्ययानुक्रमणो निरूप्यते। मुह्यन्ते यद्वर्धमने वेदवादिनो ब्रह्मादयो हेष भिन्नति मे मतिं यथा भ्राम्यत्ययो ब्रह्मन् स्वयमाकर्षन्निधौ यथा तथा मे भिद्यते चक्रपाणिर्यदृच्छया। नारद उवाच एतावद्ब्रह्मणः योक्त्वा विररामा महामतिः तं निर्भरस्यार्थकुपितः सदीनो राजसेवकाम् आनीयामातामरे वेत्र
मयसस्करं कुलाङ्गारस्य दुर्बुद्धे चतुर्थोऽशोदितोद्यमः दैत्येय चन्दनवने जातोऽयं कण्टकद्रुमः यनमूर्होन्मूरपरशोर्विष्णोनालायितोर्भगाम् इति तं विविधोपाये भीषयस्तर्जनादिभिः प्रहारं ग्राहयामास त्रिवर्गस्योपपादनम् तत एनं गुरुञ्जातजेयश्चतुष्टयं दैत्येन्द्रियं दर्शयामास मात्रे मृष्टामलङ्कृतं पादयोपतितं बालं प्रदेनन्द्याशिषासुरः परिष्वज्य चिरं दौर्भ्यां निर्वृतम् आरोप्याङ्कमवघ्राय मूर्धन्याश्रुकराम्बुभिः आसिञ्चन् विकसन्वक्त्रामिदमाह युधिष्ठिरा हिरण्यकश्यपुरुवाच प्रहादानुच्यतां तात स्वधीतं किञ्चिदुत्तमं कालेन तावदायुष्मन् यद् शिक्षत गुरोर्भवान् प्रह्लादोवाच श्रवणं कीर्तनं विष्णुस्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यामात्मनिवेदनम् इति पुंसः पिता विष्णुर्भक्तश्चेन्नवलक्षणा क्रियते भगवन्त्यद्धा तन्मन्ये धीरमुत्तमम् निशम्येतः सुतवचो हिरण्यकशिपुस्तदा गुरुर्पुत्रमुवाचेदं रुषा प्रसूरिताधरा ब्रह्मबन्धो किमेतत्ते विवक्षं श्रियता सदा असारं ग्राहितो बालो मामानाधृत्य दुर्मते सन्ति ह्यसाधवो लोके दौर्मैत्रा छद्मवेषणा तेषादुमेत्यघं काले रोगापातकिनाम्यव गुरुपुत्रवाच न मत्परिणीतं न परिणीतं सुतो वदत्येष तवेन्द्रशत्रो नैसर्गिकीयं मतिरस्य राजन् नियच्य मन्युं कददास्मनामानहम् नारदवच गुरुणेमं प्रतिपुरोक्तो भूय आह सुरासुतं न चेत् गुरुमुखीयं ते कुतो भद्रा सती मतिः प्रह्लादोवाच मतिर्न कृष्णे परतः स्वतो वा मिथ्योभिपद्येद गृहभृतानाम् अदान्दगोभिर्विशदां तमिस्रं पुनः पुनश्चर्वितचर्वणानां न ते विदुस्वार्थगतिं हि विष्णुं दुराशया ये बहिरर्थमानिराम् अन्धा यथान्धैरुपनीयमाना वाचि सतन्त्या मुरुदां निबद्धा नैषा मतिस्तावदुरुक्रमाङ्घ्रिं स्पृशत्यनर्थापगमो यदर्थ महीयसां पादरजोऽभिषेकं निष्किञ्चनानां न वृणीत यावत् इत्युक्तो परतं पुत्रं हिरण्यकशिपुरुषा अन्धीकृतात्मा सङ्गा निरस्यन् महीतले आहामर्षरुषाविष्टा कषायी भूतलोचनः बध्यतामा स्वयं बध्यो निःसारयदनैरिताम् अयं ते भ्रातृः सोऽयं हित्वा स्वान् सुहृदोगद्धमाम् पितृभ्यहन्त्रुय्यः पादौ विष्णोर्दासवदर्शति विष्णोरवासाधसो किं नु करिष्यत्य समञ्जस सौहृदं दुस्त्यजं पितृरहाद्य पञ्चहायनम् परोप्यपत्यं हितकिञ्जथौषधम्
स्वदेहजोऽप्यामयवसुतो हिता चिञ्जातदङ्गं यदुतात्मनोहितं शेषं सुखं जीवदयद्विवर्जना सर्वैरूपायर्हन्तव्यः सम्भोज शयनासनैः सुलिङ्गधरा शत्रुमुनिर्दृष्टमिवेन्द्रियं नैरितास्ते समादिष्टा भर्ता वै शूलपाणया तिङ्मन्द्रष्टा करालास्यास्ताम्रश्मश्रु शिरोरुहा नन्दन्तो भैरवानादां छिन्दे भिन्दितिवादिनाम् आसीनं चाहनन् शूलैः प्रहादं सर्वमर्मसुः परिब्रह्मण्यनिर्देशे भगवत्याखिलात्मनि युक्तात्मन्यफलासन् न पुण्यस्यैव सत्क्रिया प्रयासे पहते तस्मिन् दैत्येन्द्र परिसङ्गिता चकार तद्वदोपायान् निर्बन्धेन युधिष्ठिरः दिग्गजैर्दन्दसुकैशः अभिचारावपातनैः मायाभिसन्निरोधैश्च गरदानैर्भोजनैः हेमवाप्याग्निसलिलैः पर्वताय कर्मणैरपि न सशाक यदा हन्तु मपापमसुरः सुतं चिन्तां दीर्घतमां प्राप्त तत्कर्तुं नाभ्युपद्यत एष मे बभ्व साधुक्तो बधोपायास निर्मितः तैस्तैर्द्रोहैरसद्भधर्मैर्मुक्ता स्वेनैव तेजसा वर्तमानो विदुरे वै बालोप्य जडधीरयम् न स्मरते मे नार्यं सूनशेपा इव प्रभो अप्रमेयानुभावोऽयमकुतश्चिन्भयो मरां नूनमेत द्विरोधेन मृत्युर्मे भविता नमः इति तं चिन्तया किञ्चिन्लान् श्रेयमधोमुखम् षण्डामर्गा वैशनशो विविक्ता इति होचतुः जितं त्वयैकेन जगत्त्रयं भ्रुवो विजृम्भणस्तमसस्तधिष्णपम् न तस्य चिन्त्यं तव नाथ जक्ष्महे न वै शिशूनां गुणदोषयोपदम् इमं तु पाशैर्वरुणस्य बद्ध्वा निदेहि भीतो न पलायते यथा बुद्धिश्च पुंसो व्यवयसाय सेवया यावद्गुरुर्भार्गव आगमिष्यति तथेति गुरुपुत्रोक्तमनुज्ञायीदमभ्युदयं ब्रवीद धर्मायस्योपदेष्टव्या राज्यं मे गृहमेदिनां धर्मार्थं च कामं च नितरां चानुपूर्वशः प्रहादायो चतुराजन् प्रसृता वनताय च यथा तिर्वर्गो गुरु वीरात्मने उपशिक्षितं न साधु मेन शिक्षां द्वन्द्वारामोपवर्णितं यदाचार्या पराभृतो गृहमेधीयकर्मसु वयस्यैर्बालकैस्तत्र सोपहूतः कृतक्षणैः अथ तान् सुलक्षणया वाचा प्रत्याभूय महामुदा उवाच विद्वान् तन्निष्ठां गिरिकृपया प्रहसन्निवा ते तु द्वन्द्वकौरवान् सर्वैः त्यक्ता क्रीडा परिच्छदः बालानादूषितधियो द्वन्द्वारामेरिते हितैः पर्युपासत राजेन्द्र तन्यस्ता हृदये क्षणः
तानाः करुणो मैत्रो महाभागवतो सुरा। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां सप्तमस्कन्धे प्रह्लादानुचरिते पंचमो पारायण अत्याचन्दमं कामा पूर्णा छन्दमनोरथा। ओम नमो भगवते वासुदेवाय। अब आगे छठे स्कंद में आता है, सप्तम स्कंद के छठे अध्याय में आता है प्रहलाद जी का असुर बालकों को उपदेश देना। ओम नमो भगवते वासुदेवाय। प्रहलाद उवाच कौमार आचरेत् प्राच्यो धर्मान् भागवतानयं दुर्लभं मानुषं जन्म तदप्यध्रुवमर्थदं यथा हि पुरुषस्येह विष्णुपादोपसर्पणं यद्देशः सर्वभूतानां प्रिय आत्मैश्वरा सुहृन् सुखमेन्द्रियगं दैत्या देहयोगेन देहिनां सर्वत्र लभ्यते दैवान् यथा दुःखमयत्नता तत् प्रयासो न कर्तव्यो यत आयुर्व्ययः परं न तथा विन्दते क्षेमं मुकुन्दाचरणाम्बुजं ततो यतेद कुशलः क्षेमाय भयमाश्रितः शरीरं पौरुषं यावन्न विपद्येत पुष्कलं पुंसो वर्षशतं तदर्थं चाजितात्मना निष्फलं यदसो रात्र्यां सेतिन्दं प्रापितस्तमः मुग्धस्य बाले कौमारे क्रीडतो ह्यादि विंशतिः धरया ग्रस्तदेहस्य यात्या कल्पस्य विंशतिः दूरापूरेण कामेन मोहेन च बलीयसा शेषं गृहेषु सक्तस्य परमतस्यापयातिः को गृहेषु पुमान् सक्ता महात्मानमजितेन्द्रिया स्नेहपाशे दृढैर्बद्धः मुत्सहेतः विमोचितुं पूर्णवर्था तृष्णां विसृजेत प्राणेभ्योऽपि यैप्सितां यं क्रीणात्यशुभिः प्रेष्ठैः तस्करः सेवको वणिकं कथं प्रियायाम् अनुकम्पितायां संगं रहस्यं रुचिरां सुमन्त्रान् सुहृत्सुजास्नेशितः शिशूनां कलाक्षराणाम् अनुरक्तचित्तः पुत्रान् स्मरस्तां दुहितिर्हृदया भ्रातॄन् पितरो च दीनौ गिरिहानमनोज्योरुपरिच्छदांश्च मृत्युश्च कुल्या पशुभिर्दवर्गान् त्यजे कुशक्रे दिवेहमानः कर्माणि लोभादवितृप्तकामः औपस्थजयहव्यं बहुमन्यमानः कथं विरज्येत दुरन्तमोहा कुटुम्बपोषाय निजायुर्न बुध्यतीर्थं विहतं प्रमत्तः सर्वत्र तापत्रयदुःखितात्मा निर्विद्यतेन स्वकुटुम्बरामहं वित्तेषु नित्याभिनिविष्टचेता विद्वांसदोषं परिवृत्तार्तो प्रीत्येह जाथाप्यजितेन्द्रियस्ता दशान्तकामो हरते कुटुम्बे विद्वान् पीठं धनुजा कुटुम्बं पुण्यं स्वलोकाय न कल्पते वै विभिन्नभावस्तमः प्रपद्येत यथा विमूढा यतो न कश्चित् क्वचिन्वा अधीरसमात्मानमलं समर्था विमोचितुं कामदृशां विहार क्रीडामृगोऽयन्निकटौ विसर्गः तत्तो विदूरात् परिहृत्य दैत्येषु सङ्गं विषमयात्मकेषु उपेत नारायणमादिदेवं समुक्तसङ्गैरिषितोपवर्गः न ह्यच्युतं प्रीणयतो बुद्ध्वायासो सुरात्मजा
आत्मवान् सर्वभूतानां सिद्धत्वादिह सर्वतः परावरेषु भूतेषु ब्रह्मान्तरस्थावरादिषु भौतिकेषु विकारेषु भूतेष्वत्थमःसु च गुणेषु गुणसाम्ये च गुणव्यतिकरे तदा एक एव परो ह्यात्मा भगवानीश्वरोऽव्यया प्रत्यगात्मस्वरूपेण दृश्यरूपेण च स्वयं व्यापकनिर्देश्यो ह्यनिर्देश्यो विकल्पितः केवलानुभवानन्दः स्वरूपः परमेश्वरः मायायान्तर्हितैश्वर्य ईयते गुणसर्गयाम् तस्मात् सर्वेषु भूतेषु दयां कुरुत सौहृदम् आसुरं भावमुन्मुच्य यया तुष्यत्यधोक्षजा तुष्टे च तत्र किमलभ्यमनन्त आद्यै किं तैर्गुणव्यतिकरादिह ये स्वसिद्धा धर्मादय किं गुणेन च काङ्क्षितेन सारञ्जुसञ्चरणयोरुपगायत्वामहं धर्मार्थकाम इति यो विहितस्त्रिवर्ग इच्छात्रयी नयदमो विविधा च वार्ता मन्ये तदैतदखिलं निगमस्य सत्यं स्वात्मार्पणं स्वहृदपरमस्य पुंसः जानम तदेतदमनं दुर्वापमाहं नारायणो नरसकः किल नारदाय एकान्तिनं भगवतः तदकिञ्चनानां पादारविन्दरजसा प्लुतदेहिनां स्यात् श्रुतमेतन्मया पूर्वं ज्ञानसंयुतं धर्मं भागवतं शुद्धं नारदादेवदर्शनात् दैत्यपुत्र ऊचुः प्रहारयितुं वयं चापि नर्तेन्यं विद्महे गुरुम् एताभ्यां गुरुपुत्राभ्यां बालानामपि ईश्वरौ बालस्यान्तः पुरस्थस्य महत्सङ्गो दुरन्वया छिन्दीन संशयं सौम्या स्याच्चेद्विश्रमस्रम्भ कारणम्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते षष्ठोपारायणा सत्या सन्तु मम कामा पूर्णा सन्तु मनोरथा धर्म की जय हो। अधर्म का नाशो प्राणी में सद्भावना विश्व का कल्याणो सत्य सनातन धर्म की जय हो। गौ माता की रक्षा हो। जयकारा शेरावालिका बोल सांचे दरबार की जय हो। जयकारा वीर बजरंगी हर हर महादेव। श्रीमद्भागवत महापुराण की जय हो। व्यास जी महाराज की जय हो। सुखदेव महाराज की जय हो। परीक्षित महाराज की जय हो। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।